विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा भगवान् रुद्रो देवता अनुग्रहप्रसादफलसिद्धिरस्तु आयुर्वर्धतां दीर्घमायुः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनाम्येव समानय स्वाहा स्वाहा श्रीं वक्रतुण्ड ह्रूं स्वाहा ओम भूर्भुवः ह्रीं ग्लौं ऐं म्रं लोपं शं शम्भो वंशः शिवो वंशः श्रीललिता पराभट्टारिका देवसिंहासनेश्वरी श्रीराजराजेश्वरी देवतस्य प्राणाय प्राणाः स्वाहा भूर्भुवः ह्रीं ग्लौं ऐं म्रं लोपं शं शम्भो वंशः शिवो वंशः श्रीराजराजेश्वरी देवतस्य जीवं मेहिताय स्वाहा भूर्भुवः ह्रीं ग्लौं ऐं म्रं लोपं शं शम्भो वंशः शिवो वंशः श्रीराजराजेश्वरी देवतस्य सर्वेन्द्रियाणि हितानि स्वाहा ओम भूर्भुवः ह्रीं ग्लौं ऐं म्रं लोपं शं शम्भो वंशः शिवो वंशः श्रीराजराजेश्वरी देवतस्य चक्षु स्तोत्र जिह्व घ्राण प्राण वायुनिलयास्य अस्मिन् बिम्बे अस्मिन् कुम्भे अस्मिन् कवचे अस्माकं कुटुम्बे सुगन्धरं दृष्टन्तु स्वाहा सुगन्धरं दृष्टन्तु स्वाहा सुगन्धरं दृष्टन्तु स्वाहा श्रीराजराजेश्वरी देवीं यज्ञमुखे आवाहयामि स्थापयामि पूजयामि नमः स्वाहा ओम